श्रीमन्नारायणीयम् दशकम् 55 अथवारिनिघोरतरम् फणिनम् व्रतवारयितुम् कृतधीर्भगवन् द्रुतमारिथतीरगनीपतरुम् विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तम् नवपल्लवतुल्यमनोज्ञरुचा हृदवारिनिदूरतरङ्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुःशतकम् तटिनी झटिति स्फुटघोषवती अध दिक्षु विदिक्षु परिक्षुभित भ्रमितोदरवारिनिनादभरैः उदकादुदगादुरगाधिपतिः त्वदुपान्तमशान्तरुषान्धमनाः फनशृङ्गसहस्रविनिसृमरज्ज्वलदग्निकणोग्रविषाम्बुधरम् पुरतः फणिनम् समलोकयथा बहुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविषश्वशनोष्म भरः स महाभुजगः परिदश्य भवन्तमनन्तबलम् समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे प्रजगेह तलेऽप्यनिमित्तशतम् समुदीक्ष्य गतायमुनाम् पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य धियासु शुचीवभरम् फणिबन्धनमाशु विमुच्य जवात् उदगम्यतः सजुषा भवता अधिरुह्य ततः फणिराजफणान् ननृते भवता मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिलत् करकङ्कणसङ्कुलसङ्क्वणितम् जहृषुः पशुपास्तु तुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि स माम् त्वमदान्तगदात्।